ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्सीदशादनं प्रणो देवी सरस्वती वाजेपर्वाजनीवतिः धीनामवित्रयवतूः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। यो देवः सविदात्माकं धियो धर्मादिगोचराः परवयेत्तस्य यद्धर्घस्तद्धरेऽन्यमुपास्महे। ओम श्रीमन्महागणाधिपतये नमः। ओम श्रीमात्रे नमः। श्रीगुरुभ्यो नमः। हरिः ओम। ओम नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो गुरुभ्यो नमो नमः। ओम मम आग्ने वर्चो भवेश्वस्तु वयन्तेन्धानस्तनवं पुष्येम मह्यन्नमन्तां प्रतिहस्ततस्तरत्रयाज्यक्षेण प्रतनाच्युतेम मम देवाः वैश्वन्तो सर्वइन्द्रावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमर्गोपमस्तो मह्यं वातः मजदेव द्रविणमाजदन्तमय्य शिरस्तमी देवहूतिः देव्याहोतारा वर्षन्त पूर्व्यार्ष्टास्यामातनवासवीराः मह्यं यदन्तो मम यः नव्याकूति सत्या मनसो मे अस्तु। ये नो मानगां कदमच्चनाहं विश्वे देवासो अधिवोचतामि दैवीषडर्वीरणनक्नोति विश्वे देवासाय हवैर्युद्धं माहास्महि प्रतिजामातनोभिर्मारदामादशदे सोमराजन् अग्निर्मन्यन् प्रदनदन् पुरस्ता अदद्धो गोपाः परिपाहिणस्त्वं प्रत्यंशो यन्तु निरुतपनसहिमिषां चित्तं प्रविधापिनेषु तु धाता धातृणं भवनयस्पदर्धेवगं सपितार विममादिशागम् यमं यज्ञं मस्कनो वा बृहस्पतिदेवा पान्तु यजमानन्यर्थात् पुरव्यचानो महेश सर्मेस्तदस्मन् हवे पुरोहोत पुरक्षो स्तनः प्रजायै हरयस्त्वमृडयेन्द्र ममानोरीर्षो मापदादाः येन सपत्न अपते भवन्त इन्द्राग्निभ्यां ववबाधामहेताम् वसवो रुद्रा आदित्या उपरि स्मृशम् अग्रञ्छेत्तारमदिराजमक्रयन् अर्वांशमिन्द्र ममतो हवामहे यो घोचदुदनजितश्रुदित्यः इमं न यज्ञं भवेषुस्व अस्तु कुर्मो हरिवो मेदिनन्त्वाः देवीं वाचमदनयं तदेवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेषु मोर्जुन्दुहानाध्येनर्वागस्मान्न पशुस्तुतयितु अयं मुहूर्तः सुमुहूर्तो अस्तु। एतत्परं सुमुहूर्तकाले सूर्य आदीनां नवानां ग्रहाणां शुभात्यन्तानुकूलता फलसिद्धिरस्तु। ओं भद्रं कर्णे विसृणयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रीरङ्गैस्तुष्टवागं सस्तनोभिः व्यशेम देवहितं यदायुः स्वस्तन इन्द्रो वृद्धस्रवाः स्वस्तनः पूषा विश्ववेदाः स्वस्तनस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः। ॐ तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे शं चतुष्पदे शं नो मित्रस्यं वरुणः शं नो भवत्तर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः। ॐ मधु वातारुताजते मधुक्षरन्ति सिन्धुवः माध्वीर्नः सन्तोष्वधीः मधुनक्तमुतोषसि मधुमात्पार्थिवगं रजः मधुद्यौरस्थुनः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः मा दीर्घावो भवन्तु नः। नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजुगं सुमयतु। अंतरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजुगं समयतु। द्वौ शान्ता साद्वितेन शान्ता सा मे शान्ता शुचुगं समयतु। पृथिवी शान्ति अंतरिक्षगं शान्तिर्द्यौ शान्तिर्भित्वा शान्तिर्। अन्तर्दिशास्यान्तरग्निस्यान्तर्वायुशान्ति आदित्यशान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिर्वापरशान्तिर्हृदोदय शान्तिरशस्त्रः शान्तिर्भवतुः पुरुषस्यान्तिर्ब्रह्म शान्तिर्ब्राह्मणशान्ति ब्राह्मणदेवा शान्तिर्शान्तिर्मे अस्तु शान्तिः। ॐ नमो वाचे या चोदिता या चानुदिता तस्मै वाचो नमो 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 वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकृभ्यो मन्त्रप्रतिभ्यो मामामृषानो मन्त्रकृभ्यो मन्त्रतपतयः पदवाद्यिनः दिशवा आस्याद्राः नमः सदसे नमः सदसस्पतये नमः सखीनां प्रोगानां चक्षुषे नमो दिवे नमः पृथिव्यै। ॐ शान्तिः शान्तिः शान्तिः। अनुहवं परिहवं परिवादं परिक्षपं दुष्स्वप्नं दुरिदं तद्विष्णोरेक उत्तमम्। अनुहूतं परिहूतं शकुनेर्यदशाकुनं मृगस्य श्रुतमक्षया तद्विशद्यो दिशाम्यहम्। आरार्ते अग्निरस्थार्वायत्परः परस्तुते निवाते त्वाभिवर्षतो स्वस्ति ते स्तु वनस्पते स्वस्ति मे स्तु वनस्पतये। नमः श्रीक्रुद्धस्य रुद्राय नमो रुद्राय श्रीक्रुद्धसदे गोष्ठमसि नमस्ते अस्तु मामाहिगंसीः। मधुजनिष्ये मधुमदिष्ये मधुवक्ष्यामि मधुमतिं देवेभ्यो उद्गाते वशकुने सामगायसि ब्रह्मपुत्र इव सवनेषु संससि। स्वस्ति नः शकुने अस्तु वरदिनः सुमना भवः। ॐ शान्तिः शान्तिः शान्तिः। ॐ इष्यवो नामरूपाभ्यां या देवी सर्वमङ्गलाः त्रयो संस्पृणान्तुं सर्वतो जयमङ्गलम्। तदेव लग्नं सिद्धनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। यत्र योगीश्वरकृष्णो यत्र पार्थो धनुर्धरः तत्र स्थिर्हृदयोर्भूतिद्रवा नीतिर्मतिर्मम। स्मृते सकलकल्याणा भाजनं यत्र जायते पुरुषस्तमदन्नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्तिस्तेष अमङ्गलम्। येषां हृदयस्थो भगवान् मङ्गलायतनं हरिः। लाभस्तेषां जयस्तेषां कदस्तेषां पराभवः। येषां देवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। ॐ श्री लक्ष्मीनारायणाय नमः। उमामहेश्वराय नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धतीवशिष्टाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो परमभागवतेभ्यो नमो नमः। आचम्य ओम अच्युताय नमः। अनंताय नमः। अच्युता अनंता गोविंदाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। मधुसूदन नमः। त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ओम ऋषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। ओम संकर्षणाय नमः। ओम वासुदेवाय नमः। ओम प्रद्युम्नाय नमः। अनिरुद्धाय नमः। ओम पुरुषोत्तमाय नमः। ओम मदोक्षजाय नमः। ओम नारसिंहाय नमः। ओम अच्युताय नमः। ओम जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मण्ये नमो नमः। उत्तिष्ठन्तो भद्रशाचाः एते धनुवारकाः एतेषाम् अविरोधेन ब्रह्म कर्म समारभे इति प्राणानायम्याः। ॐ भूः। ओं शिवः ओं महः ओं जनः ओं तपः ओं सत्यं तत्सप्रपरेण्यं भर्गो देवश्रीं जनः प्रचोदयात् ओमापो ज्योतिरसामृतं ब्रह्म बोद्भवस्वरम् अस्य यजमानस्याहवपात्ता समस्तदुर्ग अक्षयद्वारसूर्यपरमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमन्नः विश्वोराज्ञेया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वत्तन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहरगुरुचरणसन्निधौ अस्मिन् वर्तमानव्यवहारिकशान्द्रमानेन प्रभवादि षष्ठियमस्तराणमध्ये शोभकृतनाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे कृष्णपक्षे त्रयोदश्यां तत्परिचतुर्दश्यां वासरः वासरस्तु मन्दवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ श्रीमान् श्रीमतः गोत्रः नामधेयः अस्य यजमानस्य गोत्रोत्पन्नाय नामदेवत्याः अस्य गोत्रोद्भवस्याः मिथुनकुलगोत्रोद्भवस्य सूर्यचन्द्रसत्यप्रकाशनामधेयस्याः सहकुटुम्बस्य सभान्तवस्य मिथुनकुलगोत्रोद्भवस्य गणेशगुप्ता नामधेयस्य सहकुटुम्बस्य सभान्तवस्य पालकुलगोत्रोद्भवस्य झांसी नामदेवत्याः सहकुटुम्बानां पैडिपालगोत्रोद्भवस्याः नागवेङ्कटकृष्णानामधेयस्य सहकुटुम्बानां वेदपालब्रह्मर्षिगोत्रोद्भवस्य सुरेशनामधेयस्य सहकुटुम्बस्य सभान्धवस्य पमिडिपल्लगोत्रोद्भवस्य वेङ्कटरमणानामधेयस्य अश्विनी नामदेवत्याः सहकुटुम्बानां भारद्वाजसगोत्रोद्भवस्य चिरञ्जीवी राजीवनामधेयस्य सहकुटुम्बस्य सबान्धवस्य चिट्नेलगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य सहकुटुम्बानां सबान्धवस्याः सिङ्गालगोत्रोद्भवस्याः पवनकुमारसिङ्गलानामधेयस्याः सिङ्गालगोत्रोद्भवस्य शकुन्तला अगर्वाल् नामधेयस्य सिङ्गालगोत्रोद्भवस्य सुनील कुमार अगर्वाल नामधेयस्य सहकुटुम्बानां सबान्धवस्य सिङ्गालगोत्रोद्भवस्य पूजा अगर्वाल नामधेयस्य सहकुटुम्बानां सबान्धवस्याः सिङ्गालगोत्रोद्भवस्य नैषा अगर्वाल नामधेयस्य सहकुटुम्बानां सिङ्गालगोत्रोद्भवस्याः वैशा अगर्वाल नामधेयस्याः सहकुटुम्बानां सबान्धवस्याः विट्टलगोत्रोद्भवस्य कोमल अगर्वाल नामदेवत्याः सहकुटुम्बानां मिथुनकुलगोत्रोद्भवस्य वीरवेङ्कटधनलक्ष्मी नरसिंहारावनामधेयस्याः सहकुटुम्बानां सबान्धवस्याः अस्या कम्मिनोलगोत्रोद्भवस्याः मोहन कार्तीकश्रीपूर्णानामदेवत्याः सहकुटुम्बानां सबान्धवस्य अस्य गोत्रोद्भवस्य काशी गोत्रोद्भवस्याः रजिया सुल्तान् नामधेयस्य सहकुटुम्बानां सबान्धवस्याः क्षेमस्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्री स्वामिनः श्रीमन्महागणाधिपतिदेवता अनुग्रहकटाक्षसिद्ध्यर्थं श्री विशेषणः पूर्वाङ्गत्वेन सकलभक्तजनानां गोत्रोद्भवस्य नामधेयस्य सहकुटुम्बस्य सबान्धवस्य क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्धिसिद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं यजमानस्य आदित्यादि जातकरीत्या आदित्यादि नवग्रह देवता दोषनिवारणासिद्ध्यर्थं सम्पूर्ण आदित्यादि नवग्रह देवता दोषनिर्हरणासिद्ध्यर्थं आदित्यादि नवग्रह देवता शुभ एकादश स्थानाधिकारयोग्यताबलप्रसादसिद्ध्यर्थं यजमानस्य इष्टकाम्यार्थमनोवाञ्छाबलसिद्धिद्वारा उन्नत उद्योग व्यापार व्यवसाय दिनदिन प्रवर्धमान कोटिलाभाधिकारयोग्यतासिद्ध्यर्थं यजमानस्य शरीर संपूर्ण आयुष्य कुशलता सिद्ध्यर्थं अनारोग्यपीडा निवारणा सिद्धिद्वारा यजमानस्याः जातकरीत्या आदित्यादि नवग्रह मध्ये विशेषितग्रह शनैश्वरग्रह देवता दोष निवारणा सिद्ध्यर्थं शनैश्वरग्रहस्य संपूर्ण अनुकूलता सिद्धिद्वारा एलिनाटि शनि अर्ध अष्टम शनि शनिपीडापशमन सिद्धिद्वारा संपूर्ण प्राणपीडापशांत सिद्धिद्वारा शेषः शनित्रयोदशी पूर्व अंगत्वेन विशेष शनैश्वरग्रह देवता अनुकूलता सिद्ध्यर्थं शनैश्वरग्रहस्याः विशेष हवनाख्यं कर्म करिष्ये। अतः प्रथमतः महागणपतिपूजां करिष्ये, तदङ्गकलशाराधनं करिष्ये। कलशे गन्धपुष्पाक्षतैरभ्यस्याः कलहस्य मुखे विष्णुकण्ठे रुद्रसमास्त्रतः मूले तत्र स्थिता ब्रह्मा मध्ये मातृणा स्वाहा कुक्षोदस्सागरः सर्वे सप्तद्वीपां वसुन्धरः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्घैषा सहिताः सर्वे कलशां समास्त्रतः आकलशे एषु दावति पवित्रे परिषिच्यते वक्ते ऋग्मेषु वर्धते आपोवा इदगं सर्वं विश्वाभूतान्यपप्राणावा आपपशवापो अन्नमापो अमृतमापो सम्राडापो विराडापो स्वराडापो छन्दागुस्यापो ज्योतिगुस्यापो यजुर्गुस्यमापो सत्यमापो सर्वा देवता आपो भूर्भुवस्वर आपो ओं गङ्गेश यमुने कृष्णे गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्धिं कुरु कृष्णवेण्या भागीरथि प्रविख्याता पञ्चगङ्गाभ्यति पदायान्तो कलशोदितेन पूजाद्रव्यान् सम्प्रोक्ष्य दक्षिणेति देवं सम्प्रोक्ष्य। पूजाद्रव्यान् सम्प्रोक्ष्य देवं सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य ॐ असुनीते पुनरसु ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनानुपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनस्रन्नं नूतनस्तीर्षादनं साङ्गां सायुधां सवाहनां सशक्ति पत्नी पुत्रपरिवारसमेतं मण्डपमध्ये हरिद्रोध्ये गणपतिमावाहयामि स्थापयामि पूजयामि। हरिद्रबिम्बे गणपतिमावाहयामि स्थापयामि पूजयामि। ॐ महा ॐ अस्वनिते पुनरस्मादिक्षोभ्रप्राणहीनो देवं जपसेमस्वरवचनं तं मनवते मणिय आनस्वस्ति अमृतं वे प्राणामृतमभप्राणानिव यदा स्थानभूतैते स्वामिन् सर्वजगन्नाथ यावत्पूजावसानकं तावत् त्वं प्रीतिभावेन बिभ्येऽस्मिन् सन्निधिं कुरु। श्रीमन्महागणाधिपतये नमः। स्थिरो भव स्थिरा भव वरदा भव सुमुखा भव सुप्रसन्ना भव स्थिरा आसनं गुरु अदध्यानम्। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्री वरदमूर्तये नमो नमः। ॐ नमो वरदपतये नमो नमः। स्वामिनः गजाननं भूतगणादिसेवितं कपित्तजम्बूफलसारभक्षणं उमाश्रुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं महागणाधिपतये नमः। वेदोक्त सम्पूर्णध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। नवरत्नहेमखचितसिंहासनां समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे शुद्ध आचमनीयां समर्पयामि। उपचारिकस्नानम् ॐ आपोहिष्टामयो भवस्थानवूर्ध्ये तथा तनामहेरण इचिक्षसे यो वस्तवतमोर्सः तस्य वाचीति हनः ऊषतीरवमातरः तस्मा अरङ्गमाम भोजस्य राजजन्मद आपो जनयदाचनः इति शुद्धोदकस्नानं समर्पयामि। ॐ अभिवस्त्रास्तु वसनानि अभिशापदीनर्षुदिगामपूजमानाः अभिचन्द्रावर्तमेनो हिरण्याभ्यस्वानो रदिनो देवसोमाः वस्त्रार्धं पुष्पं समर्पयामि। अक्षतां समर्पयामि। यज्ञापवीतं परमं पवित्रं प्रजापतेयत्सहजं पुरस्तातु आयुष्यमग्र्यं प्रथमं च शुभ्रं यज्ञापवीतं फलमस्तु तेजः। उपवीतार्थाक्षतां समर्पयामि। श्रीगन्धं परिकल्पयामि। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीशनीम् ईश्वरीकं सर्वभूतानां तामयव श्रीमिति गन्धं परिकल्पयामि। आजनेते पराजने दूर्वा आरन्धपुष्पणैः प्रदाश्चमण्डरीकानि समुद्रस्य गृहादि मे गन्धस्मरणादनवेश्वरि चन्दनादिपुष्पं समर्पयामि। पुष्पैश्च पूजयामि। ॐ ॐ ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णिकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। गणाधिपाय नमः। धूमकेतु नमः। गणाध्यक्षाय नमः। पालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्भाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ कुमारगुरवे मूषकवाहनाय नमः। पार्वती प्रजनन्दनाय नमः वं श्रीमन्महागणाधिपतिवताय नमो नमः वं नानाविधपरमलपत्रपुष्पाक्षपूजां समर्पयामि। स्वामिनः धूपमाग्रापयामि। ॐ वनस्पत्युद्धवेदिव्यर् वनस्पत्युद्धवेदिव्यर्नानापदगन्धैः करे सर्वदेवानां धूपोऽयं दिग्विजितां धूपमाग्रापयामि। धूपान्तरं साक्षात् सूर्यदीप नमस्कारान् समर्पयामि। धूपदीपानन्तरमतः नैवेद्यं ददामि। ओं प्रोक्ष्य ओं बुद्धवस्वः। ओं बुद्धवस्वः तत्सर्वरेण्यं भर्गो देवश्रीं हीर्यो जनः प्रचोदयात् सत्यं वर्तेन प्रशिक्षामि अमृतमसमृताभिसरणसि। अवसरनैवेद्याय च महागणाधिपतिदेवताभ्यो नमो नमः। अवसरनैवेद्याय च कदलीफलानि निवेदयामि। ओं प्राणाय स्वाहा, ओं अपानाय स्वाहा, ओं यानाय स्वाहा, वदानाय स्वाहा, शवानाय स्वाहा ब्रह्मणे नमो नमः। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्ध आचमनीयं समर्पयामि। ताम्बूलचरणात् नमस्कारान् समर्पयामि। सूर्यवरेश्य कर्पूरेन्नाकवल्लीधलयर्जितं मः मुक्ताचूर्णसमायुक्तं ताम्बूलप्रतिगृह्यतां ताम्बूलं समर्पयामि। मङ्गलकर्पूरनीराजनम्। मङ्गलकर्पूरनीराजनं ओं सम्राडिं च विराडिं च अभिस्यर्याचनो गृहे लक्ष्मीराष्ट्रश्रियामके मातकं सृजामसि हिरण्यपात्रमदो पूर्णं दरातमदो स्थानेति एकदात् ब्रह्मणोपहरति एकदा तदादि सन्ततश्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। आनन्ददिव्यकर्पूरनीराजनं दर्शयामि। नीराजनं तद् शुद्ध आचमनीयां समर्पयामि। हर हर नमः पार्वतीपतये हर हर महादेव हर गणेश महाराज की जय। ओं सुमकस्य एकदन्तस्य कपिलो गजकर्णिकः लम्भोदरसर्कटर्कराजोगणाधिपः धूम्रकिटगणाध्यक्षपालचन्द्रो गजाननः वक्रतुण्डसर्पकर्णेहेरम्बस्कन्दपूर्व्यः षोडशैताननामानि यपडे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निक्रमे ततः संग्रामे सर्वकार्येषु विघ्नस्तनजायते। आगुध्वजाय विद्महे गजवक्त्राय धीमहि तन्नो विघ्नः प्रचोदयात्। एकदन्तं चतुरहस्तं पाशं कुशिदारणं रथं च वरदं मत्स्येद्भ्राणं मूषिकध्वजं रक्तं लम्भोदरं शूर्पकर्णक्तवासं रक्तगन्धानृत्ताङ्गं रक्तपुष्पैश्च पूजितं भक्तानेकपनिन्देवनिकत्कारणमुच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्याति नित्यं स योगी योगिनां वरः। नमो वरातपतये नमो गणपते नमः परमपतपते नमः सहस्रम्भोदराज एकदन्ताय विघ्नविनाशने शिवशताय श्रीवरदमूर्तये नमो नमः। श्रीमन्महागणाधिपते नमः। वेदोक्तार्थमपाधारवन्दयोः सुवर्णदिव्य मन्त्रपुष्प अञ्जलिं समर्पयामि। वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। तः आत्मप्रतिनमस्कारार्थम् अक्षदान् समर्पयामि। पुनः पूजां करिष्ये। छत्रं धारयामि। शामरं वीर्यं मृत्युं दर्शयामि। गीतं श्रावयामि। आन्दोलिकानारोहयामि। समस्तराजोपचार भक्त्योपचार शक्त्योपचार यन्त्रोपचार देवीजोपचार षोडशोपचार पूजां समर्पयामि। यस्य स्मृत्या च नामोख्या तव पूजा क्रियादिष्युः न्यूनं सम्पूर्णतां याति सद्ये वन्दे गणाधिपः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर परमेश्वरी गणाधिप यत्पूजितं मया देव परिपूर्णं तदस्मि। अनया ध्यानावाहन षोडशोपचार पूजां भगवान् सर्वात्मक एतत्तलं श्रीमन्महागणाधिपतिदेवता सुप्रीता सुप्रसन्ना वरदा भवतु। एतत्तलं श्रीपरमेश्वरार्पणमस्तु। ओं नमस्ते ओं लं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वदं कलितं ब्रह्मासि त्वं साक्षाद्धात्मासि नित्यं। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। महागणाधिपतिदेवताय नमो नमः। वेदोक्तः पुनः पूजां समर्पयामि। यज्ञेन यज्ञमयन्तर्भासनवानं प्रमाण्य सनतिहनाकमहिमान् त्रिभुवे साध्यासन्तर्वाह महागणपतिं यदास्थानं प्रवेशं शोभनाद्ये क्षेमाय पुनः पुनः आगमनाय च। ॐ भूर्भुवस्वः ॐ अग्निं प्रतिष्ठाप्य ఇంకా ఉంది ఒక పావు గంట. ఓం భూర్భువస్సురమితి ప్రతిష్టాప్య ఓం భూర్భువస్సురం ఓం భూర్భువస్సురమితి ప్రతిష్టాప్య భూర్భువస్సురం చత్వారి శృంగాత్రయోస్య పాదాద్యే ద్వే శీర్షే సప్తహస్తాసోస్యాః త్రిదా బద్ధో వృషభోరోరవీతి మహాదేవం త్యాజ్ఞావివేశ సప్తహస్రశృంగార్పయద్విషితः త్రిదా స్వాహాంత దక్షిణే పార్శ్వే దేవీం వామే సదాం తదాహ బిభ్రదక్షిణస్థై సుశక్తిమన్నం సుతం తమం తామరం విజరం వామే కృతపాత్రం తదారయన్నమేషారూఢం జటాబద్ధం గౌరవర్ణం మహాసం ధూమం దుహిం లోహితాశ్చి సప్తాశ్చి సర్వకామదం ఆత్మాభిముఖమాశీనిం ఏవం ధ్యాయేదుతాశం ఏష హి దేవా ప్రతిసోను సర్వः సవుగర్భే అంతః స బీజాయమానా స జన్మాన ప్రత్యున్మకాస్తిష్ఠతి విశ్వతో ముఖా హేత్ప్రాన్మకాగ్నే మమ అభిముఖో భవాః. हेत्प्राम्नकाग्ने मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यदोक्त जिह्वया हविर्गृहाणा ॐ भूर्भुवः तत्सवर्वरेण्यं भर्गो देवश्रीमहि धियो जनः प्रचोदयात् सोदकेन पाणिना अग्निं प्रसमूह्य अग्निमलङ्कृत्य अग्नये नमः हुतवहाय नमः हुतासने नमः कृष्णवर्तने नमः देवमुखाय नमः सप्तैपामाः वैश्वानराय नमः जातवेदसे नमः अग्निं परिषिञ्चति अदितेन मन्यस्वाहा अनमतेन मन्यस्वाहा सरस्वतेन मन्यस्वाहा देवशविद प्राशावीः. देवशविद प्राशावीः. ओं 1 2 3 4 ओं 1 2 3 4 1 2 3 4 अग्नये स्वाहा. उत्तरार्धपूर्वार्धे अग्नाय इदं नमः. ओं 1 2 3 4 1 2 3 4 सोमाय स्वाहा. दक्षिणार्धपूर्वार्धे सोमाय इदं नमः. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्ष तनग्स्वाहा. महागणाधिपतय इदं नमः. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्ष तनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. ओं गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनशृण्वन्नोतिभिस्शीर्षादनग्स्वाहा. महागणपतय इदं नमः. तदङ्ग विघ्नगणपतय हवनं करिष्ये. ओं नमो व्रातपते नमो गणपते नमः प्रणपतपते नमः सहस्रम्भोदराय एकदन्तादिविघ्नविनाशने शुभशुताय श्रीवरदमूर्तये नमो नमः स्वाहा. ओं नमो व्रातपतये नमो गणपते नमः प्रणपतपते नमः सहस्रम्भोदराय एकदन्ताय विघ्नविनाशने शुभशुताय श्रीवरदमूर्तये नमो नमः स्वाहा. ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपते नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमः स्वाहा। ओम नमो व्रातपतये नमो ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपते नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्वलम्भोदराय एकदन्ताय विघ्नविनाशने शूषिताय श्रीवरदमूर्तये नमो नमः स्वाहा। विघ्नगणपतये इदं नमः। अनेन पतञ्जलेन शनैश्वरग्रहदेवता हवनं करिष्ये। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ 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 शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। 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 ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। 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 संवातवार्तरव अपसृत शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। ॐ शमग्निरग्निविस्करच्छन्नस्त्रसूर्यः संवातवार्तरव अपसृत स्वाहा। श्यामाग्निरग्निविस्तरच्चन्नस्तप्रचूर्यः संवाता भात्रभवचत स्वाहा। ओं श्यामाग्निरग्निविस्तरच्चन्नस्तप्रचूर्यः संवाता भात्रभवचत स्वाहा। श्यामाग्निरग्निविस्तरच्चन्नस्तप्रचूर्यः संवातो वात्रप अपसृत स्वाहा। ओं श्यामाग्निरग्निविस्तरच्चन्नस्तप्रचूर्यः संवातो वात्रप अपसृत स्वाहा। श्यामाग्निरग्निभिस्करः छन्नस्तप्रचूर्यः संवातो भात्रप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो वात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो वात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो वात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो वात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो वात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परप अपसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः शम्भातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। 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 श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परप अपसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। श्यामाग्निरग्निभिस्करः छन्नस्तप्रचूर्यः संभातो भात्परपापसृत स्वाहा। ओं श्यामाग्निरग्निभिस्करच्छन्नस्तप्रचूर्यः। शम्भातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः शम्भातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं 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 शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं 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 शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं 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 शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा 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 ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा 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 ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं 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 शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः संभातो वात्परप अपसृत स्वाहा ओं शमग्निरग्निविस्करच्छन्दस्तपदसूर्यः शम्भातो वात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो भात्परप अपसृत स्वाहा शमग्निरग्निभिस्करः छन्नस्तवद सूर्यः सम्भातो भात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो वात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो वात्परपापसृत स्वाहा शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो भात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः शम्भातो भात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो भात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो भात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः शम्भातो भात्परपापसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो भात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो वात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो वात्परप अपसृत स्वाहा शमग्निरग्निभिस्करच्छन्नस्तवद सूर्यः सम्भातो वात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः शम्भातो भात्परपापाश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो वात्परपापश्रित स्वाहा वं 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 शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः शम्भातो भात्परपापश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः शम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः शम्भातो भात्परप अपसृत स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा शम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः शम्भातो भात्परपापश्रित स्वाहा वं शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः सम्भातो भात्परपापश्रित स्वाहा श्रेष्ठग्रहाय नमः वं यमाय तमुखं यमगुं विघ्नागच्छत्यग्निरोधो अलङ्कृतः प्रजापतेन प्रदीता निन्याविष्टाजातानि परिता बभूव कामस्य जहमस्तनस्य वयज्ञस्यामपयोरीणाम् अधिदेवता पृच्छदेवता सहिता शनेश्वरग्रहाय इदं नमः। अनेन भगवान् सर्वात्मकः शेषः शनित्रयोदशी पर्वदिनमहोत्सवाङ्गत्वेन शनेश्वरग्रहदेवता विशेषप्रीतिकरदेवता हवनाख्यं कर्म करिष्यमाणादु पूर्णाहुति अन्त्यहोमाख्यं कर्म करिष्ये। पूर्णाहुति होमाख्यं कर्म करिष्यमाणः पूर्णाहुति अधिष्ठानदेवताभ्यो नमो नमः। पूर्णाहुति अधिष्ठानदेवतायै नमो नमः। पूर्णाहुति देवता आवाहनं कर्म करिष्यमाणः। ओं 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 प्रजापते नत्तदेतानन्या विश्वाजातानि परिजाबभवा यत्कामास्ते हमस्तन्नास्तु वयग्स्यामपतयोरयीणां महतः प्रजापतय इदं न मम प्रजापतयदन्न मम। ओं भूस्वाहा अग्नय इदं नमः। ओं भवस्वाहा वाजवे इदं नमः। ओं भुवस्वाहा ओं सूर्याय इदं नमः। ओं यज्ञस्य कर्मणोत्यरीरितं यद्धान्युवः मिहाकरम् अग्निष्ठत्वत्रस्वगं सुहृतं करोति स्वाहा। अग्नये शिष्टकृतम् इदं न मम। अग्नये शिष्टकृतम् इदं न मम। शून्य आपो बहिः अत्र दीया परिदीयः अठार समिधौ प्रहरति। अस्मिन् प्रकृते कर्मणि अविज्ञातादाद प्रायश्चित्तानि करिष्ये। ज्ञाताज्ञातादि सकलदोषनिवारणार्थम् अनाज्ञातत्रयं कर्मान्तरितकर्मलोप कर्म विपर्यासप्रायश्चित्तार्थं त्वन्नो अग्ने सत्त्वन्नो अग्न इति स्वराक्षरापदवृतावर्णो लोपप्रायश्चित्तार्थम् आविर्घेर्धृतिः वाङ्मियामलोप प्रायश्चित्तार्थमिदं विष्णु त्रयम्बकमिति। अनाज्ञातं यदाज्ञातं यज्ञस्य क्रियते विदु अग्ने तदस्या कल्पयत्वकं वेत्सा यदा तदध् स्वाहा। अग्नाय इदं न मम। अग्नये इदं न मम। अग्नये इदं न मम। पुनस्वादित्यास्य रुद्रावनस्विमिद्नागं परब्रह्माणो पुनर्ब्रह्मणो वसुनिधयज्ञैः गुरुतेन त्वं तनुवो वृद्रस्य स्वाहा। तस्यानुटुः यज्ञामानस्य खामा स्वाहा। अग्नये वसुनिधाय इदं न मम। ओं भू स्वाहा। अग्नये इदं नमः। भो स्वाहा। वायवे इदं न मम। ओं सुव स्वाहा। सूर्याय इदं न मम। ओं भूर्भुवस्व स्वाहा। प्रजापतय इदं न मम। संरक्षाल्याः आत्मतो प्राणानायम्याः विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः सङ्कल्पप्रभृतिः एतावत्पर्यन्तं नानाप्रकारेण सम्भावितसकलदोषनिर्हरणार्थं सर्वप्रायश्चित्तार्थं प्रायश्चित्तं करिष्ये। ओं भूर्भुवस्व स्वाहा। प्रजापतय इदं न मम। द्वादश गृहीतेनाज्येन स्रवं पूरयित्वा ओं एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश। एकादश द्वादश सप्तदे अग्नि समित सप्त इह्वा सप्तरे सप्तदाम प्रियाणि सप्तहोत्रा सप्तदात्त यजन्ति सप्तयोनीरा प्रणस्वा घृतेन स्वाहा। अग्नये सप्तवत इदं न मम। अग्नये सप्तवत इदं न मम। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेव आप्नोति अधोऽयं वै पूर्णाहुतिः। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। स्वाहा। पूर्णाहुतिः मुहूर्तः सुमुहूर्तो अस्तु। ओं वशोद्धारां ज्योति वसोर्मेधारासति एव येषाहूयते गुर्तस्य एव। ओं वसोद्धारां जुहोते वसोर्न्वेधारा सति एषा हूयते घृतस्य वा येनामेषाराधामुष्मल्लोके पिन्वमानोपतिष्ठति। आज्येन ज्योति तेजो वा आज्यं तेजो वसोद्धारा तेजसा तेजसैव तेजो वरुन्धेनो कामाभि वसोद्धारा कामयेन वरुन्धेयं कामयेत प्राणानस्यान्नमाज्यम्। अग्ना विष्णो सजोषेमा वर्धन्त वाङ्गिरः जुम्नैर्वाजेविदा गजम्। पूर्णाहुतिमुहूर्तः सुमुहूर्तो अस्तु। एतत्रं सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां फलसिद्धिरस्तु।